इयम् आकाशवाणी। सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचकः कृष्णप्रसादोपाध्यायः। आदौ मुख्य वार्ताः। प्रधानमन्त्रिणा नरेन्द्रमोदिना ह्यः गुजराते विधानसभा निर्वाचनाय भाजपेति दलाय प्रचाराभियानस्य प्रारम्भः कृतः। गुजरात हिमाचल प्रदेशयोः प्रचाराभियानं सजवं प्रवर्धते। सैन्याधिकारिणां सम्मेलनस्य अद्य नवदेहल्यां शुभारम्भो विधीयते। विदेशमन्त्री सुब्रह्मण्यम् जयशंकरः अद्यारभ्य द्विदिवसीय यात्रायां रूसदेशं गमिष्यति। संयुक्तराष्ट्र जलवायु सम्मेलनं ह्यः मिस्रदेशस्य शर्म अल शेख इति क्षेत्रे समारभत। अपि च क्रीडावार्तासु, हॉकी क्रीडायां भारतीयदलेन स्पेनदेशं त्रिअंकानां प्रत्युत्तरे एकांकस्यान्तरालेन पराजितम्। स्पर्धेयम् ओडिशायाः भुवनेश्वरे आसीत्। एशियाई मुष्टामुष्टि प्रतिस्पर्धायां शिव थापा ऐतिहासिकं षष्ठतमं पदकमपि प्राप्तवान्। अथ वार्ताः विस्तरेण। प्रधानमन्त्रिणा नरेन्द्रमोदिना ह्यः गुजराते विधानसभा निर्वाचनाय भाजपेति दलाय प्रचाराभियानस्य प्रारम्भः कृतः। हिमाचलप्रदेशस्य विधानसभा निर्वाचनमभिलक्ष्य च दलस्य राष्ट्रिय अध्यक्षेण जगत्प्रकाश नड्डा इत्यनेन शिमलानगरे ह्यः संकल्पपत्रं प्रकाशितम्। अनेनैव सह केन्द्रीयमन्त्रिणा अनुराग ठाकुरेण घोषितं यत् महाजनसम्पर्क अभियानम् आराज्यं प्रवर्तते। उपक्रमेऽस्मिन् अद्य नैकाः राजनीतिक गतिविधयः अनयोः प्रदेशयोः भविष्यन्ति। भारतीय जनता पार्टीति दलपक्षतः तस्य राष्ट्रिय दलाध्यक्षः शिमलाजनपदस्य कतिपय विधानसभा क्षेत्रेष् द्वारं प्रतिद्वारं गत्वा प्रचारं करिष्यति। तत्रैव सूचना प्रसारण मन्त्री अनुराग ठाकुरः कांगड़ा चम्बा हमीरपुर जनपदेष् अनेकाः सभाः सम्बोधयिष्यति। अपरतः कांग्रेस दलस्य नेत्री प्रियंका वाड्रा अपि ऊना जनपदस्य हरोली क्षेत्रे परिवर्तन प्रतिज्ञा इत्याख्यां सभां सम्बोधयिष्यति। सैन्याधिकारिणां सम्मेलनस्य अद्य नवदिल्ल्यां शुभारम्भो विधीयते, यत्र सेनायाः भावि रणनीति विषये विचार विमर्शो विधास्यते। विदेशमन्त्री सुब्रह्मण्यम् जयशंकरः अद्यारभ्य द्विदिवसीय यात्रायां रूसदेशं गमिष्यति, यत्र सः द्विपक्षीय चर्चायां रूसदेशस्य विदेशमन्त्रिणा सर्गी लैब्रोव इत्यमुना सह मिलिष्यति। रूसदेशस्य उपप्रधानमन्त्रिणा सह अपि डॉ जयशंकरस्य मेलनं सम्भावितमस्ति, यो हि रूसदेशस्य व्यापार विनिमयस्यापि मन्त्रित्वेन कार्यं पश्यति। एषा यात्रा अस्मिन् सन्दर्भे महत्वपूर्णमस्ति, यत्र नवम्बर मासस्य चतुर्थे दिनांके रूसदेशस्य एकता दिवसे राष्ट्रपतिना व्लादिमीर पुतिनेन भारतस्य प्रशंसा कृता आसीत्। संयुक्तराष्ट्र जलवायु सम्मेलनं ह्यः मिस्रदेशस्य शर्म अल शेख इति क्षेत्रे समारभत। सम्मेलनमिदं नवम्बर मासस्य अष्टादश दिनांकं यावत् प्रचलिष्यति। उपक्रमेऽस्मिन् भारतीयेन मन्त्रेण भूपेन्द्र यादवेन भारतीय शिविरात्मकस्य कुटीरस्य उद्घाटनमपि कृतम्। अस्मिन् सम्मेलने विंशत्यधिक एकशत देशानां प्रतिनिधयः प्रतिभागित्वं कुर्वन्ति। मिस्रदेशस्य विदेशमन्त्रिणा समेह शौकरी इत्यनेन उद्घाटनभाषणे उक्तं यत् विश्वनेतारः जलवायु परिवर्तन इति विषये निर्णयं स्वीकुर्वन्तः एतत् न विस्मरिष्यन्ति यत् रूसदेशीयेन सैन्याभियानेन यूक्रेनदेशे खाद्योर्जयोः संकटं समुत्पादितमस्ति। क्रीडावार्तास् हॉकी क्रीडायां भारतीयदलेन स्पेनदेशं त्रिअंकानां प्रत्युत्तरे एकांकस्यान्तरालेन पराजितम्। स्पर्धेयम् ओडिशायाः भुवनेश्वरे आसीत्। एशियाई मुष्टामुष्टि प्रतिस्पर्धायां शिव थापा ऐतिहासिकतया षष्ठं पदकमपि प्राप्तवान्। इतः पूर्वं सः पञ्च पदकानि विजितवान् आसीत्। शिव थापा एशियाई प्रतिस्पर्धायाः सर्वोत्तमः पुरुष क्रीडकत्वेन च घोषितः। वायु गुणवत्ता प्रबन्धनायोगेन सम्पूर्णे राष्ट्रिय राजधानी क्षेत्रे परिमापक पद्धतौ प्रतिक्रिया कार्ययोजनायाः चतुर्थ चरणं तत्काल प्रभावेन निरस्तीकृतम्। निर्णयोऽयं ह्यः परिमापक पद्धत्याः अनुशीलनानन्तरं प्रतिक्रिया कार्ययोजनायाः समीक्षा संगोष्ठ्याम् आयोगेन कृतम्। समितिः दिल्लीक्षेत्रस्य समग्र वायु गुणवत्तायां महत्वपूर्णं परिष्कारात्मकं परिवर्तनम् अवलोकयत्। इति वार्ताः।